श्रीमद्विष्ण्वङ्घ्रिनिष्ठातिगुणगुरुतमः श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वलजलजलसत्पांसवोऽस्मान् पुनन्तु। वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मितश्रीधवलितककुभा प्रेमभारं बभार। विष्णोरत्युत्तमत्वादखिलगुणगणैस्तत्र भक्तिं गरिष्ठाम् संश्लिष्टे श्रीधराभ्याममुमथ परिवारात्मना सेवकेषु यत्सन्धत्ते विरिञ्चि श्वसनविहगपानन्त रुद्रेन्द्रपूर्वेष्वाध्यायंस्तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तम्।